सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम्। अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराहकल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः उत्तरायणः ग्रीष्मऋतुः ज्येष्ठमासस्य शुक्लपक्षचतुर्थी तिथिः भृगुवासरश्च चुकाप्त सप्तविंशत्यधिक-एकपञ्चाशत्शतं विक्रमसंवत् 2200 मे मासस्य 30 तारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। ଫଳପତ୍ର ପୂର୍ଣ୍ଣ ବଡ଼ ଗଛ ଆଶ୍ରୟ ନେଲେ ଯଦି ବା ଫଳ ନ ମିଳେ ଦଇବର ବଳେ, ତେବେ ସୁଦ୍ଧା ଛାୟା ତହିଁ ପାଇବ ନିଶ୍ଚୟ, ଜୀବନ ଶାନ୍ତି ଲଭିବ ନାହିଁଟି ସନ୍ଦେହ।